अथ अष्टमस्कन्धः स्वायम्भुवस्य माहात्म्यम् तथा यज्ञस्य वैहरेः गजेन्द्रनक्रग्रहणम् हरिणामोचनम् तथा अजितावतारमाहात्म्यम् देवचिन्ता ततः परम् दैत्यानाम् च जयोपायः देवानां हरिणा स्मृतः मन्दरानयनं प्रोक्तम् मथनं क्षीरसागरे कूर्मावतारमाहात्म्यम् विशोत्पत्तिः प्रकीर्तिता उच्चैश्रवाश्वगजयोः पारिजातस्य सम्भवः रमावतारः कथितः रमासौन्दर्यवर्णनम् वरस्यान्वेषणं प्रोक्तम् विवाहोऽप्यजितस्य हि वार्ष्ण्याश्च समुत्पत्तिः अमृतस्य च सम्भवः धन्वन्तरिसमुत्पत्तिः अमृताहरणं तथा मोहिनीवर्णनं दैत्य वञ्चनाकरणं तथा अमृतप्राशने राहोः शिरसच्छेदनं तथा पुनः पुरुषरूपत्व स्वीकारो यमनं तथा दैत्यदानवयुद्धं च ततो दैत्यपराजयः रुद्रस्य मोहनं प्रोक्तम् ततो बलिसमुन्नतिः वामनावतारमाहात्म्यम् विराड्रूपस्य वर्णनम् सर्गापहारः सम्प्रोक्तः बिलवासो बले स्मृतः मत्स्यावतारमाहात्म्यम् तथा सत्यव्रतस्य च स्कन्धेऽस्मिन्नष्टमेऽध्यायाः त्रयोविंशतिकीर्तिताः इति अष्टमस्कन्धः। श्रीकृष्णार्पणमस्तु।